ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् द्वाविंशतितमं दशकम् अजामिलोपाख्यानम्। अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् सुधृष्टशीलां मदाकुलाम्। स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नामयुते सुते रतिम्। समृत्युकाले यमराजकिङ्करान् भयङ्करां स्त्रीनभिलक्षयन् भिया पुरामनाक्त्वत्स्मृतिवासनाबलात् जुहावनारायण नामकं सुतम्। दुराशयस्यापि तदा त्वनिर्गतत्वदीयनामाक्षरमात्रवैभवात् पुरोऽभिपेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोरमाः। अमुञ्च सम्पार्श्य विकर्षतो भटान् विमुञ्चते त्यारुरुधुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापन्निखिलन्यवेदयन्। भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि भो दण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे। श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृन्तति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे। अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे। नृणाम बुद्ध्यापि मुकुन्दकीर्तनम् दहत्यघौघान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदान् इति प्रभो त्वत्पुरुषा बभाषिरे। इतीरितैर्याम्य भटैरपाश्रिते भवद्भटानां च गणेति रोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्रापि भवद्भटैरसौ स्वकिङ्करावेदनशङ्कितो यमः त्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्यानशिशिक्षदुच्चकैः सदेव वातालयनाथ पाहि माम्। इति श्रीमन्नारायणीये अजामिलोपाख्यानं नाम द्वाविंशतितमं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।